दशरथकृतशनिस्तोत्रं दशरथोवाच प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन् सरितः सागरा यावद्द्यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्येवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मसृजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलरोमणेथ वै नमः नमो दीर्घाय शुष्काय कालदष्ट्रनमोऽस्तु ते नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करेभयदाय च अधो दृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसादकुरु मे सौरे वारदो भवभास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि ममसितम् अद्य प्रभृतिपिङ्गाक्ष पीडा न कस्यचेत् प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन् सरितः सागरा यावद्द्यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम् एवमस्तु शनिप्रोक्तं प्रोक्तं वरलब्ध्वा तु शाश्वतम् प्राप्येवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीतुष्टो वरं वरं सुव्रत नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय देहाय, च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोमणेथ वै नमः नमो दीर्घाय शुष्काय कालदष्ट्रनमोऽस्तुते नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करेभयदाय च अधो दृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशमयान्ति समूलतः प्रसादकुरु मे सौरे वारदो भवभास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि ममैप्सितम् अद्य प्रभृतिपिङ्गाक्ष पीडादेयानकस्य चेत् प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन् सरितः सागरा यावद्द्यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्येवं तु वरं राजा भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मसृजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलरोमणेथ वै नमः नमो दीर्घाय शुष्काय कालदष्ट्रनमोऽस्तु ते नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करीभयदाय च अधो दृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसादकुरु मे सौरे वारदो भवभास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि मैप्सितम् अद्य प्रभृतिपिङ्गाक्ष पीडादेया न कस्यचेत् प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं सरितः सागरा यावद्द्यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्येवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मसृजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोमणेथ वै नमः नमो दीर्घाय शुष्काय कालदष्टनमोऽस्तु ते नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करेभयदाय च अधो दृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसादकुरु मे सौरे वारदो भवभास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहिममेप्सितम् अद्य प्रभृतिपिङ्गाक्ष पीडादेया न कस्यचेत् प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन् सरितः सागरा यावद्द्यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्येवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मसृजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलरोमणिथ वै नमः नमो दीर्घाय शुष्काय कालदष्ट्रनमोऽस्तु ते नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करेभयदाय च अधो दृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसादकुरु मे सौरे वारदो भवभास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि मम अद्य प्रभृतिपिङ्गाक्षपीडादेया न कस्यचेत् प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन् सरितः सागरा यावद्द्यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्येवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीतुष्टो वरं वरं सुव्रत नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय देहाय, च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलरोमणेथ वै नमः नमो दीर्घाय शुष्काय कालदष्ट्रनमोऽस्तु ते नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करीभयदाय च अधो दृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः कुरु मे सौरे वारदो भवभास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि ममैप्सितम् अद्य प्रभृतिपिङ्गाक्ष पीडादेया न कस्यचेत् प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन् सरितः सागरा यावद्द्यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतम् प्राप्येवं तु वरं राजा कृतकृत्यो क्रत्य भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मसृजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोमणेथ वै नमः नमो दीर्घाय शुष्काय कालदष्ट्रनमोऽस्तु ते नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करीभयदाय च अधो दृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यमयोगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसादकुरु मे सौरे वारदो भवभास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि मम अद्य प्रभृतिपिङ्गाक्ष पीडादेया न कस्यचेत् प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन् सरितः सागरा यावद्द्यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्येवं तु वरं राजा कृतकृत्योभवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मसृजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलरोमणेथ वै नमः नमो दीर्घाय शुष्काय कालदष्ट्रनमोऽस्तु ते नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करीभयदाय च अधो दृष्टेह नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसादकुरु मे सौरे वारदो भवभास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि ममैप्सितम् अद्य प्रभृतिपिङ्गाक्ष पीडा न कस्यचेत्